रामः रामं कृष्णः कृष्णं गोविन्दः गोविन्दं विवेकानन्दः विवेकानन्दं आञ्जनेयः आञ्जनेयं दयानन्दः दयानन्दं हस्तः हस्तं हस्तं चषकः चषकं कंसः कंसं चमसः चमसं मार्जकः मार्जकं प्रकोष्ठः प्रकोष्ठं विद्यालयः विद्यालयं चिकित्सालयः रामः कुत्र गच्छति रामः वाटिकां गच्छति
अतरजीवम वेदः वेदम् कोशः कोशम् भगवद्गीता भगवद्गीता कविता कविता कादम्बरी कादम्बरी रामायणम् रामायणम् रामायणमेव अनिता पठति गुरु अपि पठति द्वयमपि प्रथम पुरुषः समीचीनम् इदानीम् अनिता वेदं पठति अनिता किं करोति अनिता वेदं पठति अनिता किं करोति अनिता कोशं पठति अनिता किं करोति अनिता भगवद्गीतां पठति अनिता किं पठति अनिता कवितां पठति अनिता किं पठति अनिता कादम्बरीं पठति अनिता किं करोति अनिता रामायणं पठति गुरुः वेदं पठति गुरुः किं पठति गुरुः वेदं पठति गुरुः किं पठति गुरुः कोशं पठति गुरुः कां पठति गुरुः कवितां पठति गुरुः कां पठति गुरुः कवितां पठति गुरुः कां पठति गुरुः कादम्बरीं पठति गुरुः किं पठति गुरुः रामायणं पठति गुरुः रामायणं पठति अहं महाभारतं पठामि अहं रामचरितमानसं पठामि अहं मेघदूतं पठामि अहं रघुवंश महाकाव्यं पठामि अहं साहित्यं पठामि अहं व्याकरणशास्त्रं पठामि अहं ज्योतिषशास्त्रं पठामि अहं वास्तुशास्त्रं पठामि अहं रसायनशास्त्रं पठामि अहं अस्त्रशास्त्रं पठामि इदानीं भवन्तः वदतु भवत्या किं किं पठन्ति पठामि अहं संस्कृतं पठामि सम्यक् वदतु पठामि सत्यं वदति अहं लेखं लिखामि अहं कवितां लिखामि
ठीक है, अहम गृह कार्यम लिखामि, अहम कक्षा कार्यम लिखामि, अहम आपणं गच्छामि, अहम कार्यालयं गच्छामि, इदानीं गच्छामि वदतु, कुत्र कुत्र गच्छन्ति? अहं कार्यालयं गच्छामि, कार्यालयं गच्छामि, अहं मन्दिरं गच्छामि, मन्दिरं गच्छामि, आपणं गच्छामि, विद्यालयं गच्छामि, आगछति अहम मंदिर तत्र आगछामि।
पात्रतः आगच्छति अहं लक्ष्मणदुर्गतः मुरुगिनगरम् आगच्छामि भवती कुतः आगच्छति आगच्छामि भवान् कुतः आगच्छति आगच्छामि भवती कुतः आगच्छति उच्च
अनुरागः निचे वदति समीचीनम् हाँ इतोपि कुकुरं वाग्मी कुकुरं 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 उच्चे उक्तति उक्तति हाँ समीचीनम् आयतन वाक्ये वदति तन्वति उच्चे उच्चे गायनं करोमि हाँ गायनं करोमि नीचे वदामि हाँ नीचे नीचे वदामि सम्यक् वदामि रोदामि रोदिमि रोदामि रोदिमि वदति नहीं सारे का ध्वनि उच्चे उच्चे प्रसारयति हाँ ध्वनि प्रसार का ध्वनि उच्चे उच्चे प्रसारयति असामि अहम निचे निचे असामि हाँ मनुष्य मनुष्य उच्चे की उच्चे निचे मनुष्य वदति वदति समीचीनं नागेश्वरः वदति वायुयानं ध्वनिप्रसारं कृत्वा ध्वनिप्रसारं करोति करोति अथवा ध्वनिं विस्तारयति विस्तारं करोति विस्तारयति समीचीनम् इदानीं यथा कार्यं वा साधेयं देहं वा पादेयम् इति गौरवपटुः उक्तवान् इदानीं हिन्दी भाषा वदामि एकं यथा जय जवान जय किसान इति लाल बहादुर शास्त्री उक्तवान् इति समीचीनं तुम मुझे खून दो मैं तुम्हें आजादी दूंगा इति सुभाष चंद्र बोस उक्तवान् समीचीनम् पुनः धर्मं रक्षतु इति युधिष्ठिरः उक्तवान् करो या मरो इति महात्मा गांधी महोदयः उक्तवान् समीचीनम् अंग्रेजों भारत छोड़ो इति महात्मा गांधी उक्तवान् सत्याग्रह आंदोलनम् इति महात्मा गांधी आरब्धवान् प्रारम्भं कृतवान् समीचीनम् संस्कृतं पठतु इति पिताजी उक्तवान् कः उक्तवान् माता पिताजी पिताजी सत्यं वदामि हा इदानीं भवन्तः वदतु किं किं श्रमं सर्वं केवलं साध्यम् इति आयति ध्येयमन्त्रम् श्रम विना किमपि न साध्यम् इति ऐ ऐ टि इत्यस्य ध्येयमन्त्रः अस्ति जय जवान् जय किसान् जय विज्ञान् इति अस्मिन् उपवेदः उक्तवान् श्रमं विना किमपि साध्यम् ऐ ऐ टि इति ऐ ऐ टि रुडिकि उक्तवान् देवन्त Thank you.
ऐसा सर्व भारतीय मम प्रकाशन भवति। हाँ, इदानीं पुनः आगच्छामि। यथा
तथा यथा हेमंतः पठति तथा नागेशः न पठति। यथा कल्पना वाक्यं वदति तथा सौम्या न वदति। यथा महात्मा गांधी आसी तथा सुभाष चंद्र बोस न आसी अथवा नास्ति वदति आसी तपति वदति। यथा महात्मा गांधी अस्ति तथा सुभाष चंद्र बोस नास्ति। यथा कृष्णः अस्ति तथा अर्जुनः नास्ति। यथा दुर्योधनः अस्ति तथा युधिष्ठिरः नास्ति। यथा गजः चलति तथा सिंहः न चलति। यथा रेलयानं धावति तथा बसयानं न धावति। यथा शशकः तीव्रं गच्छति शीघ्रं गच्छति तथा कच्छपः न गच्छति। जैसे राम थे वैसे लक्ष्मण थे। यथा राजा तथा प्रजा जैसे जैसा राजा होगा वैसे प्रजा होगी। हम एक किलोमीटर परिमितं तः
10 किलोमीटर परिमिता प्रतिदिन धावामि। समझा? अहम एक घोरा घोरा इति घंटा इति ना हां ये घंटे से अहम एक घोरा अतः हां घोरा एक घोरा अतः घोरा द्वय पर्यंतं क्रीडामि। समझा? अहम 10 निमेष तक निमेष तक मिला हां हम 10 निमेष तक 20 निमेष पर्यंत स्नान करोमि अथवा भोजन करोमि। समझना कहा द्वितीयम तसे एवं भवति सेकंड को के सेकंड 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 या मतलब पल एवं पड़ता है पल अथवा क्षण एक क्षण से समझा। समझना यानी ऐसा को भी अस्त चिंतन तो धारी अस्त आर्य भ्रमण करो समझना तो सर्वप्रथम गृह अस्ति गृह अस्ति आर्य गृहतः उपहार गृह पर्यंत गच्छति। समझना? हाँ उपहार गृहतः आपण पर्यंत गच्छति आपणतः कार्यालय पर्यंत गच्छति कार्यालय अच्छा
घटिका पूरे अस्ति अथवा भविष्यति समझे ना ये वक्तुं शक्नोमि गणेशस्य प्रवासः कदातः कदा पर्यन्तं कुत्र अस्ति गणेशस्य प्रवासः चतुर्विंशति दिनांकः पञ्चविंशति